गन्धाक्षस बाह्याभ्यंतर शुचिः। आइए स्वस्तिनो बृहस्पतिर्ददातु भद्रं कर्णेभिः शृणुयाम देवा भद्रं पश्येमाक्षभिर्यजत्राः स्थिरैरङ्गैस्तुष्टुवांसस्तनुभिर्व्यसेमहि देवहितं यदायु। थोड़ा सा ये फूल से देवी को तिलक कीजिए मैडम, आप भी चंदन और चावल से। स्वस्ति न इंद्रो वृद्धस्रवाः स्वस्ति न पूषा विश्ववेदाः स्वस्ति नस्तारक्षोरिष्टनेमि स्वस्ति नो बृहस्पतिर्ददातु भद्रं कर्णेभिः शृणुयाम देवा भद्रं पश्येमाक्षभिर्यजत्राः स्थिरैरङ्गैस्तुष्टुवांसस्तनुभिर्व्यसेमहि तं यदायु। गन्धाक्षतपुष्पं समर्पयामि। उधर से ऊपर से लेंगे जैसे मनो भुनक्तु सह वीर्यं करवावहै तेजस्विनावधीतमस्तु मा। बोलो श्री अम्बे मात की जय। अखंड ब्रह्मांड
તારો ગરબો જાતમ જો ઘૂમે ગોળે ગો પાવાગઢની પોળ મારે જો તારી ઓઢણી રાતી ચોક ઉડે રંગ છો પાવાગઢની પોળ મારે લો તારી